ॐ श्री श्रीनिवासस्तोत्रम्। ॐ श्रीरामजयम्। ॐ सद्गुरु श्री त्यागराजस्वामिने नमो नमः। ॐ श्रीनिवासाय विद्महे लक्ष्मीवराय धीमहि तन्नो विष्णु प्रचोदयात्। श्रीनिवासं सलक्ष्मीकं वेङ्कटाद्रिशुभालयं सप्ताचलप्रभासन्तं लक्ष्मीकान्तं नमाम्यहम्। आनन्दानिलयावासं परमानन्दसंलयम् अचलानन्दसंवर्धं लक्ष्मीकान्तं नमाम्यहम्। पतिताश्रयपादाब्जं शरणार्थिकृपाकरं कराभयप्रदं वन्दे लक्ष्मीकान्तं नमाम्यहम्। मुखतेजोजितार्कं तं कारुण्यमयवीक्षितं स्मितानानामनोहारं लक्ष्मीकान्तं नमाम्यहम्। पद्मावतीपतिं श्रीदं मनः पद्मसुवासनं पद्मनेत्राविमुक्तारं लक्ष्मीकान्तं नमाम्यहम्। सर्वाभीष्टवराप्तं तं सर्वव्यापिररार्थकं सर्वपापविनाशं च लक्ष्मीकान्तं नमाम्यहम्। षट्शत्रुसूदनं मालं दहरात्मलयावहं कलिप्रत्यक्षदैवं तं लक्ष्मीकान्तं नमाम्यहम्। वसुदं वासुदेवं तं लक्ष्मीकटाक्षकारकम् आयुरारोग्यसम्पत्तिं लक्ष्मीकान्तं नमाम्यहम्। रोगहं वरदं शान्तं वरासप्तगिरीश्वरं वेङ्कटेशसुनामानं लक्ष्मीकान्तं नमाम्यहम्। नागाचलप्रभावं तं वररागालयस्थितं स्वररागसुधामिष्टं लक्ष्मीकान्तं नमाम्यहम्। सप्तस्वरप्रियारामं सङ्गीतस्वरपूजितं त्यागब्रह्मसुसङ्गीतं लक्ष्मीकान्तं नमाम्यहम्। मङ्गलं श्रीनिवासाय लक्ष्मीपाय सुमङ्गलं त्यागब्रह्मशियोगाय पुष्पार्चिताय मङ्गलम्। श्रीनिवासं सलक्ष्मीकं वेङ्कटाद्रिशुभालयं सप्ताचलप्रभासन्तं लक्ष्मीकान्तं नमाम्यहम्। आनन्दानिलयावासं परमानन्दसंलयम् अचलानन्दसंवर्धं लक्ष्मीकान्तं नमाम्यहम्। पतिताश्रयपादाब्जं शरणार्थिकृपाकरं कराभयप्रदं वन्दे लक्ष्मीकान्तं नमाम्यहम्। मुखतेजोजितार्कं तं कारुण्यमयवीक्षितं स्मितानानामनोहारं लक्ष्मीकान्तं नमाम्यहम्। पद्मावतीपतिं श्रीदं मनः पद्मसुवासनं पद्मनेत्राविमुक्तारं लक्ष्मीकान्तं नमाम्यहम्। सर्वाभीष्टवराप्तं तं सर्वव्यापिररार्थकं सर्वपापविनाशं च लक्ष्मीकान्तं नमाम्यहम्। षट्शत्रुसूदनं मालं दहरात्मलयावहं कलिप्रत्यक्षदैवं तं लक्ष्मीकान्तं नमाम्यहम्। वसुदं वासुदेवं तं लक्ष्मीकटाक्षकारकम् आयुरारोग्यसम्पत्तिं लक्ष्मीकान्तं नमाम्यहम्। रोगहं वरदं शान्तं वरासप्तगिरीश्वरं वेङ्कटेशसुनामानं लक्ष्मीकान्तं नमाम्यहम्। नागाचलप्रभावं तं वररागालयस्थितं स्वररागसुधामिष्टं लक्ष्मीकान्तं नमाम्यहम्। सप्तस्वरप्रियारामं सङ्गीतस्वरपूजितं त्यागब्रह्मसुसङ्गीतं लक्ष्मीकान्तं नमाम्यहम्। मङ्गलं श्रीनिवासाय लक्ष्मीपाय सुमङ्गलं त्यागब्रह्मशियोगाय पुष्पार्चिताय मङ्गलम्। श्रीनिवासं सलक्ष्मीकं वेङ्कटाद्रिशुभालयं सप्ताचलप्रभासन्तं लक्ष्मीकान्तं नमाम्यहम्। आनन्दानिलयावासं परमानन्दसंलयम् अचलानन्दसंवर्धं लक्ष्मीकान्तं नमाम्यहम्। पतिताश्रयपादाब्जं शरणार्थीकृपाकरं कराभयप्रदं वन्दे लक्ष्मीकान्तं नमाम्यहम्। मुखतेजोजितार्कं तं कारुण्यमयवीक्षितं स्मितानानामनोहारं लक्ष्मीकान्तं नमाम्यहम्। पद्मावतीपतिं श्रीदं मनः पद्मासुवासनं पद्मनेत्राविमुक्तारं लक्ष्मीकान्तं नमाम्यहम्। सर्वाभीष्टवराप्तं तं सर्वव्यापिररार्थकं सर्वपापविनाशं च लक्ष्मीकान्तं नमाम्यहम्। षट्शत्रुसूदनं मालं दहरात्मलयावहं कलिप्रत्यक्षदैवं तं लक्ष्मीकान्तं नमाम्यहम्। वसुदं वासुदेवं तं लक्ष्मीकटाक्षकारकम् आयुरारोग्यसम्पत्तिं लक्ष्मीकान्तं नमाम्यहम्। रोगहं वरदं शान्तं वरासप्तगिरीश्वरं वेङ्कटेशसुनामानं लक्ष्मीकान्तं नमाम्यहम्। नागाचलप्रभावं तं वररागालयस्थितं स्वररागसुधामिष्टं लक्ष्मीकान्तं नमाम्यहम्। सप्तस्वरप्रियारामं सङ्गीतस्वरपूजितं त्यागब्रह्मसुसङ्गीतं लक्ष्मीकान्तं नमाम्यहम्। मङ्गलं श्रीनिवासाय लक्ष्मीपाय सुमङ्गलं त्यागब्रह्मशियोगाय पुष्पार्चिताय मङ्गलम्। श्रीनिवासं सलक्ष्मीकं वेङ्कटाद्रिशुभालयं सप्ताचलप्रभासन्तं लक्ष्मीकान्तं नमाम्यहम्। आनन्दानिलयावासं परमानन्दसंलयम् अचलानन्दसंवर्धं लक्ष्मीकान्तं नमाम्यहम्। पतिताश्रयपादाब्जं शरणार्थीकृपाकरं कराभयप्रदं वन्दे लक्ष्मीकान्तं नमाम्यहम्। मुखतेजोजितार्कं तं कारुण्यमयवीक्षितं स्मितानानामनोहारं लक्ष्मीकान्तं नमाम्यहम्। पद्मावतीपतिं श्रीदं मनः पद्मासुवासनं पद्मनेत्राविमुक्तारं लक्ष्मीकान्तं नमाम्यहम्। सर्वाभीष्टवराप्तं तं सर्वव्यापिररार्थकं सर्वपापविनाशं च लक्ष्मीकान्तं नमाम्यहम्। षट्शत्रुसूदनं मालं दहरात्मलयावहं कलिप्रत्यक्षदैवं तं लक्ष्मीकान्तं नमाम्यहम्। वसुदं वासुदेवं तं लक्ष्मीकटाक्षकारकम् आयुरारोग्यसम्पत्तिं लक्ष्मीकान्तं नमाम्यहम्। रोगहं वरदं शान्तं वरासप्तगिरीश्वरं वेङ्कटेशसुनामानं लक्ष्मीकान्तं नमाम्यहम्। नागाचलप्रभावं तं वररागालयस्थितं स्वररागसुधामिष्टं लक्ष्मीकान्तं नमाम्यहम्। सप्तस्वरप्रियारामं सङ्गीतस्वरपूजितं त्यागब्रह्मसुसङ्गीतं लक्ष्मीकान्तं नमाम्यहम्। मङ्गलं श्रीनिवासाय लक्ष्मीपाय सुमङ्गलं त्यागब्रह्मशियोगाय पुष्पार्चिताय मङ्गलम्। श्रीनिवासं सलक्ष्मीकं वेङ्कटाद्रिशुभालयं सप्ताचलप्रभासन्तं लक्ष्मीकान्तं नमाम्यहम्। आनन्दानिलयावासं परमानन्दसंलयम् अचलानन्दसंवर्धं लक्ष्मीकान्तं नमाम्यहम्। पतिताश्रयपादाब्जं शरणार्थीकृपाकरं कराभयप्रदं वन्दे लक्ष्मीकान्तं नमाम्यहम्। मुखतेजोजितार्कं तं कारुण्यमयवीक्षितं स्मितानानामनोहारं लक्ष्मीकान्तं नमाम्यहम्। पद्मावतीपतिं श्रीदं मनः पद्मसुवासनं पद्मनेत्राविमुक्तारं लक्ष्मीकान्तं नमाम्यहम्। सर्वाभीष्टवराप्तं तं सर्वव्यापिररार्थकं सर्वपापविनाशं च लक्ष्मीकान्तं नमाम्यहम्। षट्शत्रुसूदनं मालं दहरात्मलयावहं कलिप्रत्यक्षदैवं तं लक्ष्मीकान्तं नमाम्यहम्। वसुदं वासुदेवं तं लक्ष्मीकटाक्षकारकम् आयुरारोग्यसम्पत्तिं लक्ष्मीकान्तं नमाम्यहम्। रोगहं वरदं शान्तं वरासप्तगिरीश्वरं वेङ्कटेशसुनामानं लक्ष्मीकान्तं नमाम्यहम्। नागाचलप्रभावं तं वररागालयस्थितं स्वररागसुधामिष्टं लक्ष्मीकान्तं नमाम्यहम्। सप्तस्वरप्रियारामं सङ्गीतस्वरपूजितं त्यागब्रह्मसुसङ्गीतं लक्ष्मीकान्तं नमाम्यहम्। मङ्गलं श्रीनिवासाय लक्ष्मीपाय सुमङ्गलं त्यागब्रह्मशियोगाय पुष्पार्चिताय मङ्गलम्। श्रीनिवासं सलक्ष्मीकं वेङ्कटाद्रिशुभालयं सप्ताचलप्रभासन्तं लक्ष्मीकान्तं नमाम्यहम्। आनन्दनिलयावासं परमानन्दसंलयम् अचलानन्दसंवर्धं लक्ष्मीकान्तं नमाम्यहम्। पतिताश्रयपादाब्जं शरणार्थिकृपाकरं कराभयप्रदं वन्दे लक्ष्मीकान्तं नमाम्यहम्। मुखतेजोजितार्कं तं कारुण्यमयवीक्षितं स्मितानानामनोहारं लक्ष्मीकान्तं नमाम्यहम्। पद्मावतीपतिं श्रीदं मनः पद्मसुवासनं पद्मनेत्राविमुक्तारं लक्ष्मीकान्तं नमाम्यहम्। सर्वाभीष्टवराप्तं तं सर्वव्यापिररार्थकं सर्वपापविनाशं च लक्ष्मीकान्तं नमाम्यहम्। षट्शत्रुसूदनं मालं दहरात्मलयावहं कलिप्रत्यक्षदैवं तं लक्ष्मीकान्तं नमाम्यहम्। वसुदं वासुदेवं तं लक्ष्मीकटाक्षकारकम् आयुरारोग्यसम्पत्तिं लक्ष्मीकान्तं नमाम्यहम्। रोगहं वरदं शान्तं वरासप्तगिरीश्वरं वेङ्कटेशसुनामानं लक्ष्मीकान्तं नमाम्यहम्। नागाचलप्रभावं तं वररागालयस्थितं स्वररागसुधामिष्टं लक्ष्मीकान्तं नमाम्यहम्। सप्तस्वरप्रियारामं सङ्गीतस्वरपूजितं त्यागब्रह्मसुसङ्गीतं लक्ष्मीकान्तं नमाम्यहम्। मङ्गलं श्रीनिवासाय लक्ष्मीपाय सुमङ्गलं त्यागब्रह्मशियोगाय पुष्पार्चिताय मङ्गलम्। श्रीनिवासं सलक्ष्मीकं वेङ्कटाद्रिशुभालयं सप्ताचलप्रभासन्तं लक्ष्मीकान्तं नमाम्यहम्। आनन्दनिलयावासं परमानन्दसंलयम् अचलानन्दसंवर्धं लक्ष्मीकान्तं नमाम्यहम्। पतिताश्रयपादाब्जं शरणार्थिकृपाकरं कराभयप्रदं वन्दे लक्ष्मीकान्तं नमाम्यहम्। मुखतेजोजितार्कं तं कारुण्यमयवीक्षितं स्मितानानामनोहारं लक्ष्मीकान्तं नमाम्यहम्। पद्मावतीपतिं श्रीदं मनः पद्मसुवासनं पद्मनेत्राविमुक्तारं लक्ष्मीकान्तं नमाम्यहम्। सर्वाभीष्टवराप्तं तं सर्वव्यापिररार्थकं सर्वपापविनाशं च लक्ष्मीकान्तं नमाम्यहम्। षट्शत्रुसूदनं मालं दहरात्मलयावहं कलिप्रत्यक्षदैवं तं लक्ष्मीकान्तं नमाम्यहम्। वसुदं वासुदेवं तं लक्ष्मीकटाक्षकारकम्। आयुरारोग्यसम्पत्तिं लक्ष्मीकान्तं नमाम्यहम्। रोगहं वरदं शान्तं वरासप्तगिरीश्वरं वेङ्कटेशसुनामानं लक्ष्मीकान्तं नमाम्यहम्। नागाचलप्रभावं तं वररागालयस्थितं स्वररागसुधामिष्टं लक्ष्मीकान्तं नमाम्यहम्। सप्तस्वरप्रियारामं सङ्गीतस्वरपूजितं त्यागब्रह्मसुसङ्गीतं लक्ष्मीकान्तं नमाम्यहम्। मङ्गलं श्रीनिवासाय लक्ष्मीपाय सुमङ्गलं त्यागब्रह्मशियोगाय पुष्पार्चिताय मङ्गलम्। श्रीनिवासं सलक्ष्मीकं वेङ्कटाद्रिशुभालयं सप्ताचलप्रभासन्तं लक्ष्मीकान्तं नमाम्यहम्। आनन्दनिलयावासं परमानन्दसंलयम् अचलानन्दसंवर्धं लक्ष्मीकान्तं नमाम्यहम्। पतिताश्रयपादाब्जं शरणार्थिकृपाकरं कराभयप्रदं वन्दे लक्ष्मीकान्तं नमाम्यहम्। मुखतेजोजितार्कं तं कारुण्यमयवीक्षितं स्मितानानामनोहारं लक्ष्मीकान्तं नमाम्यहम्। पद्मावतीपतिं श्रीदं मनः पद्मसुवासनं पद्मनेत्राविमुक्तारं लक्ष्मीकान्तं नमाम्यहम्। सर्वाभीष्टवराप्तं तं सर्वव्यापिररार्थकं सर्वपापविनाशं च लक्ष्मीकान्तं नमाम्यहम्। षट्शत्रुसूदनं मालं दहरात्मलयावहं कलिप्रत्यक्षदैवं तं लक्ष्मीकान्तं नमाम्यहम्। वसुदं वासुदेवं तं लक्ष्मीकटाक्षकारकम् आयुरारोग्यसम्पत्तिं लक्ष्मीकान्तं नमाम्यहम्। रोगहं वरदं शान्तं वरासप्तगिरीश्वरं वेङ्कटेशसुनामानं लक्ष्मीकान्तं नमाम्यहम्। नागाचलप्रभावं तं वररागालयस्थितं स्वररागसुधामिष्टं लक्ष्मीकान्तं नमाम्यहम्। सप्तस्वरप्रियारामं सङ्गीतस्वरपूजितं त्यागब्रह्मसुसङ्गीतं लक्ष्मीकान्तं नमाम्यहम्। मङ्गलं श्रीनिवासाय लक्ष्मीपाय सुमङ्गलं त्यागब्रह्मशियोगाय पुष्पार्चिताय मङ्गलम्। श्रीनिवासं सलक्ष्मीकं वेङ्कटाद्रिशुभालयं सप्ताचलप्रभासन्तं लक्ष्मीकान्तं नमाम्यहम्। आनन्दनिलयावासं परमानन्दसंलयम् अचलानन्दसंवर्धं लक्ष्मीकान्तं नमाम्यहम्। पतिताश्रयपादाब्जं शरणार्थिकृपाकरं कराभयप्रदं वन्दे लक्ष्मीकान्तं नमाम्यहम्। मुखतेजोजितार्कं तं कारुण्यमयवीक्षितं स्मितानानामनोहारं लक्ष्मीकान्तं नमाम्यहम्। पद्मावतीपतिं श्रीदं मनः पद्मसुवासनं पद्मनेत्राविमुक्तारं लक्ष्मीकान्तं नमाम्यहम्। सर्वाभीष्टवराप्तं तं सर्वव्यापिररार्थकं सर्वपापविनाशं च लक्ष्मीकान्तं नमाम्यहम्। षट्शत्रुसूदनं मालं दहरात्मलयावहं कलिप्रत्यक्षदैवं तं लक्ष्मीकान्तं नमाम्यहम्। वसुदं वासुदेवं तं लक्ष्मीकटाक्षकारकम् आयुरारोग्यसम्पत्तिं लक्ष्मीकान्तं नमाम्यहम्। रोगहं वरदं शान्तं वरासप्तगिरीश्वरं वेङ्कटेशसुनामानं लक्ष्मीकान्तं नमाम्यहम्। नागाचलप्रभावं तं वररागालयस्थितं स्वररागसुधामिष्टं लक्ष्मीकान्तं नमाम्यहम्। सप्तस्वरप्रियारामं सङ्गीतस्वरपूजितं त्यागब्रह्मसुसङ्गीतं लक्ष्मीकान्तं नमाम्यहम्। मङ्गलं श्रीनिवासाय लक्ष्मीपाय सुमङ्गलं। त्यागब्रह्मशियोगाय पुष्पार्चिताय मङ्गलम्। श्रीनिवासं सलक्ष्मीकं वेङ्कटाद्रिशुभालयं सप्ताचलप्रभासन्तं लक्ष्मीकान्तं नमाम्यहम्। आनन्दनिलयावासं परमानन्दसंलयम् अचलानन्दसंवर्धं लक्ष्मीकान्तं नमाम्यहम्। पतिताश्रयपादाब्जं शरणार्थिकृपाकरं कराभयप्रदं वन्दे लक्ष्मीकान्तं नमाम्यहम्। मुखतेजोजितार्कं तं कारुण्यमयवीक्षितं स्मितानानामनोहारं लक्ष्मीकान्तं नमाम्यहम्। पद्मावतीपतिं श्रीदं मनः पद्मासुवासनं पद्मनेत्राविमुक्तारं लक्ष्मीकान्तं नमाम्यहम्। सर्वाभीष्टवराप्तं तं सर्वव्यापिररार्थकं सर्वपापविनाशं च लक्ष्मीकान्तं नमाम्यहम्। षट्शत्रुसूदनं मालं दहरात्मलयावहं कलिप्रत्यक्षदैवं तं लक्ष्मीकान्तं नमाम्यहम्। वसुदं वासुदेवं तं लक्ष्मीकटाक्षकारकम् आयुरारोग्यसम्पत्तिं लक्ष्मीकान्तं नमाम्यहम्। रोगहं वरदं शान्तं वरासप्तगिरीश्वरं वेङ्कटेशसुनामानं लक्ष्मीकान्तं नमाम्यहम्। नागाचलप्रभावं तं वररागालयस्थितं स्वररागसुधामिष्टं लक्ष्मीकान्तं नमाम्यहम्। सप्तस्वरप्रियारामं सङ्गीतस्वरपूजितं त्यागब्रह्मसुसङ्गीतं लक्ष्मीकान्तं नमाम्यहम्। मङ्गलं श्रीनिवासाय लक्ष्मीपाय सुमङ्गलं। त्यागब्रह्मशियोगाय पुष्पार्चिताय मङ्गलम्। श्रीनिवासं सलक्ष्मीकं वेङ्कटाद्रिशुभालयं सप्ताचलप्रभासन्तं लक्ष्मीकान्तं नमाम्यहम्। आनन्दनिलयावासं परमानन्दसंलयम् अचलानन्दसंवर्धं लक्ष्मीकान्तं नमाम्यहम्। पतिताश्रयपादाब्जं शरणार्थिकृपाकरं कराभयप्रदं वन्दे लक्ष्मीकान्तं नमाम्यहम्। मुखतेजोजितार्कं तं कारुण्यमयवीक्षितं स्मितानानामनोहारं लक्ष्मीकान्तं नमाम्यहम्। पद्मावतीपतिं श्रीदं मनः पद्मासुवासनं पद्मनेत्राविमुक्तारं लक्ष्मीकान्तं नमाम्यहम्। सर्वाभीष्टवराप्तं तं सर्वव्यापिररार्थकं सर्वपापविनाशं च लक्ष्मीकान्तं नमाम्यहम्। षट्शत्रुसूदनं मालं दहरात्मलयावहं कलिप्रत्यक्षदैवं तं लक्ष्मीकान्तं नमाम्यहम्। वसुदं वासुदेवं तं लक्ष्मीकटाक्षकारकम् आयुरारोग्यसम्पत्तिं लक्ष्मीकान्तं नमाम्यहम्। रोगहं वरदं शान्तं वरासप्तगिरीश्वरं वेङ्कटेशसुनामानं लक्ष्मीकान्तं नमाम्यहम्। नागाचलप्रभावं तं वररागालयस्थितं स्वररागसुधामिष्टं लक्ष्मीकान्तं नमाम्यहम्। सप्तस्वरप्रियारामं सङ्गीतस्वरपूजितं त्यागब्रह्मसुसङ्गीतं लक्ष्मीकान्तं नमाम्यहम्। मङ्गलं श्रीनिवासाय लक्ष्मीपाय सुमङ्गलं। त्यागब्रह्मशियोगाय पुष्पार्चिताय मङ्गलम्। इति सद्गुरु श्री त्यागराजस्वामिनः शिष्यया भक्तया पुष्पया कृतं श्री श्रीनिवासस्तोत्रं गुरौ समर्पितम्। ॐ शुभम् अस्तु।